शुक्लां ब्रह्मविचारसारपरमां माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां हस्ते स्फटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां विद्याप्रदां शारदाम्। अस्तु पुनश्चैकवारं भवतां समेषामपि हार्दं स्वागतमस्ति। अद्यतन संस्कृत संभाषणस्य सद्यस्य कक्षायां तर्हि अद्यतनं पञ्चाङ्गं 5127तमः युगाब्दः सूर्योत्तरायणम् आषाढमासः ग्रीष्मर्तुः शुक्लपक्षः एकादशी तिथिः रविवासरः विशाखा नक्षत्रम् आंग्लतिथेरनुसारं 2025तमवर्षस्य जुलाई मासस्य 7तमः दिनाङ्कः। भवतां सर्वेषां कृते मङ्गलं भूयात्। मम स्पष्टतया गच्छति खलु? आमाम्। यदि कस्मात् अपि गृहात् अनावश्यक ध्वनिः आगच्छति चेत् भवन्तः म्यूट् कुर्वन्तु। गतदिवसे यत् पठितवन्तः एकवारं तस्य पुनः स्मरणं कुर्मः, अनन्तरं वयम् अग्रे चलिष्यामः। बहु व्यजनस्य ध्वनिः तु नागच्छति तां पार्श्वे? न। अस्तु, तर्हि सर्वप्रथमं वयं गतदिवसे पठितवन्तः वर्णमाला विषये। वर्णमाला का? वर्णानां समूहः इति भवति वर्णमाला। माला इत्युक्ते आवलिः, पङ्क्तिः, समूहः। नाम समूहानाम् आवलिः भवति, पङ्क्तीनाम् आवलिः भवति, तदेव अस्ति माला। वर्णानां माला इति वर्णमाला। तस्मिन् भेदद्वयं, स्वराः व्यञ्जनानि च। स्वयं राजन्ते इति स्वराः, नाम यस्य उच्चारणं स्वयमेव भवति ते स्वराः इत्युच्यन्ते। येषाम् उच्चारणं स्वराणां सहायतया भवति ते स्वयमेव, येषाम् उच्चारणं स्वयमेव कर्तुं न शक्नुमः ते भवन्ति, तानि भवन्ति व्यञ्जनानि। अनन्तरमस्ति लौकिकसंस्कृतसाहित्ये 13 स्वराः सन्ति। ते के? अ, आ, इ, उ, रि, लृ, ए, ऐ, ओ, औ। एवं प्रकारेण अत्र 13 स्वराः अभवन्। ततः परं वयं पठितवन्तः व्यञ्जनानि। व्यञ्जनानि 33। तेषु वर्गीयाणि व्यञ्जनानि 25, अवर्गीयाणि 8। तेष्वपि अवर्गीयाणि व्यञ्जनानि यानि सन्ति तेषु भेदद्वयम्, अन्तस्थाः ऊष्माणः। गणोऽन्तस्थाः इत्यनेन सूत्रेण यवरल इत्येते अन्तस्थाः, शलमूष्माणः इत्यनेन सूत्रेण श, श, स, ह एते 4 कुस्मसंज्ञकाः। 13 स्वरेषु 5 ह्रस्वस्वराः। इतोपि एतेषां नामानि सन्ति किं? मूलस्वराः, अथवा ह्रस्वस्वरः तु अस्ति एव मूलस्वरः। मूलस्वरः आ, इ, लृ। यदि तत्रैव उच्यते कति दीर्घस्वराः भवन्ति अथवा सन्ति, किमुत्तरम्?
आ इ उ री तो दीर्घस्वराः कति संख्या कति इति प्रश्नः अष्ट भवति चेत् अष्ट तेष्वपि पश्यामः चेत् रूपेण तु आ इ उ ते दीर्घस्वराः मूलदीर्घस्वराः किन्तु ए ऐ ओ औ एते चत्वारः संयुक्तदीर्घस्वराः यतोहि अत्र संयुक्तव्यञ्जनम् अस्ति कथम् इति वयम् उच्चारणं स्थानं यदा पठिष्यामः तत्र पश्यामः वारं वारं तत्र त्यक्तं नास्ति त्रयस्त्रिंशत् व्यञ्जनेषु वर्गीयानि पञ्चविंशतिः क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ ण त थ द ध न प फ ब भ म नाम पञ्चवर्गाः भवन्ति तेषु पञ्चवर्णाः भवन्ति अनन्तरमस्ति एतेषां विषये उक्तवान् एव अयोगवाहाः एते चत्वारः भवन्ति अनुस्वारः विसर्गः जिह्वामूलीयः उपध्मानीयः कं खं चं टं तं पम् इत्यादिकम् अनुस्वारः विसर्गः कः खः सः इत्यादिकं रामः कृष्णः जिह्वामूलीयः कखाभ्यां पूर्वं प्रागर्धविसर्ग यदा कातः पूर्वं खातः पूर्वं विसर्गः भवति तदा तस्य अर्धविसर्गवत् उच्चारणं भवति यथा रामः करोति कृष्णः खादति कृष्णः साक्षात् नो बन्द यथा भवन्तः न जाने कृतवन्तः वा न कृतवन्तः तत्र भवति स्म गाय गायक बछड़ा गाय गुप् इति कुर्वन्ति न तथैव अत्रापि अस्ति रामः करोति कृष्णः खादति अग्रे अस्ति उपध्मानीयः उपध्मानीयेषु तत्र पकारात् अथवा फकारात् पूर्वं यदि विसर्गः अस्ति तत्र भवति अर्धविसर्गवत् तत्रापि भवति रामः पठति कृष्णः फलं खादति अनन्तरं संयुक्तवर्णविषये वयं पठितवन्तः अत्र पुनः वक्तव्यस्य मन्ये आवश्यकता नास्ति भवन्तः अत्र द्रष्टुं शक्नुवन्ति अनन्तरं कथम् एतेषां वर्णविच्छेदः भवति बहवः किं कुर्वन्ति यथा क्षत्रियः इति अस्ति बहवः अत्र कुर्वन्ति मात्रां पूर्वं स्थापयन्ति यथा क्षत्रियः इति अस्ति त्र इत्यस्मात् पूर्वं नाम तकारात् पूर्वं ते इत्यस्य मात्रां तत्र स्थापयन्ति एतदपि असमीचीनमस्ति यतोहि पूर्वं वर्णः भविष्यति सा वर्णः ततः परं मात्रा तस्य भविष्यति तदर्थमेव अत्र दत्तम् अस्ति अनन्तरं वयं पठितवन्तः ह्रस्वस्वराः के एकमात्राकालिकः यः स्वरः भवति ह्रस्वस्वरः भवति एतेषां ह्रस्वस्वराणाम् उच्चारणार्थम् एकमात्राकालः आवश्यकः भवति इत्यनेन सूचितः भवति तथैव तत्रैव दीर्घस्वराः ये भवन्ति तत्र द्विमात्राकालिकः समयः अपेक्षते तर्हि तत्र दीर्घस्वराणाम् उच्चारणार्थं द्विमात्राकालः आवश्यकः भवति अग्रे अस्ति प्लुतस्वराः प्लुतस्वरेषु तत्र त्रिमात्राकालः आवश्यकः भवति त्रिमात्राकालः इत्युक्ते तत्र अस्य ज्ञानं कथं भविष्यति अस्य ज्ञानं मूलरूपेण यदा कस्यापि आह्वानं भवति गृहेषु वयं पश्यामः माता आह्वयति कमपि तदा तत्र एवमेव आह्वयति राम बच्चे न एवं कश्चित् आह्वयति तदा प्लुतस्वरस्य अस्य उदाहरणं कृष्ण अत्र गौश्चरति संस्कृतव्याकरणे एकं प्रसिद्धः उदाहरणमस्ति तत्र भगवतः कृष्णस्य नाम अस्ति किन्तु ममापि नाम तस्मिन् आगच्छति नाम तस्य एव नाम स्वीकृतवान् अत्र त्रि इत्यस्य चिह्नं भवति तेन ज्ञानं भवति यत् अत्र प्लुतस्वराः एते सन्ति नाम उच्चारणार्थं त्रिमात्राकालः इत्युक्ते 3 बार पलक सामान्यतया झपकाएं ह्रस्वस्वराणाम् 1 बार पलक झपकाना दीर्घस्वरेषु 2 बार प्लुतस्वरेषु 3 बार एवमेव अत्र आवली मध्ये अत्र दत्तमस्ति कथं कीदृशं केषाम् उच्चारणं भवति लृकारस्य दीर्घत्वं न भवति लृकारः ह्रस्व एव नाम प्लुतस्वरेषु अपि गणना भवति किन्तु यदि पाणिनीयशिक्षायां पठामः चेत् तत्र पाणिनीयशिक्षायां प्लुतस्वरः अपि लृकारस्य न गृह्यते इदानीम् आगच्छामः स्पर्शव्यञ्जनेषु तत्र एकं सूत्रम् अस्ति कादयो मावसानाः स्पर्शाः यदा भवन्तः लघुसिद्धान्तकौमुदीं पठिष्यन्ति
तत्र साक्षात् रूपेण एवं लिखितं भवति। तर्हि कादयो मावसानाः स्पर्शाः। अत्र पश्यामश्चेत् कातः का आदयः, कातः आरभ्य मा अवसानाः, नाम मा पर्यन्तम्। अवसान इत्युक्ते समाप्ति। यदा कातः आरम्भं कुर्मः किन्तु मा मध्ये समाप्तिर्भवति तस्य, तदा तत्र एतेषां वर्णानां संज्ञा का भवति? स्पर्श। किमर्थं स्पर्श संज्ञा भवति? यतोहि जिह्वया सम्बन्धः अस्ति। जिह्वा यत्र स्पर्शं करोति वा यस्मात् ध्वनिः निस्सरति तत्र ते वर्णाः नाम स्पर्शाख्याः भवन्ति, स्पर्शसंज्ञकाः भवन्ति। तर्हि क, क, ग, घ, ङ एते कवर्गीयाः। अनन्तरं ततः परं च, च, ज, ध, ञ एते चवर्गीयाः। ट, क, ठ, ढ, ण एते टवर्गीयाः। ट, ठ, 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 ण एते तवर्गीयाः। प, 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 म एते पवर्गीयाः। पातः मा पर्यन्तं प्रतिवर्गं पञ्च वर्णाः भवन्ति। तर्हि पञ्चगुणकं पञ्च, पञ्चविंशतिः वर्णाः अभवन्। अत्र समस्या तु नास्ति कस्यचित्? किसी को कोई? तर्हि वदन्तु स्पर्शसंज्ञकाः वर्णाः के कति भवन्ति? स्पर्शसंज्ञकाः स्पर्शव्यञ्जनानि कति भवन्ति? 25 न? तर्हि स्पर्शव्यञ्जनानि 25 भवन्ति। तत्र इतोपि तेषां संज्ञा का? स्पर्शव्यञ्जनात् परं अपि किमपि नामस्ति? वर्गीयाणि व्यञ्जनानि। पूर्वमेव पठितवन्तः वयं न? वर्गीयाणि व्यञ्जनानि। तर्हि वर्गीयाणि व्यञ्जनानि इत्यपि वयं वक्तुं शक्नुमः न? चलन्तु अग्रे चलामः। अनन्तरं वर्गीयव्यञ्जने व्यञ्जनात् परम् अवर्गीयाणि व्यञ्जनानि आगच्छन्ति। तस्य भेदद्वयम् अस्ति न? अन्तस्थव्यञ्जनानि, ऊक्ष्मव्यञ्जनानि। अन्तः नाम ध्वनिः यदा उच्चारणं कुर्मः, यदा ध्वनिः अन्तः एव भवति, पूर्णरूपेण न निस्सरति, तदा नाम लघुप्रयासः करणीयः भवति। तत्र उच्चारणे सति अस्माकम् अधिकः प्रयासः न भवति। तर्हि यथा य, ब, र, ल, तर्हि एते चत्वारः अभवन्। अत्र किमस्ति? अधिकः प्रयासः न करणीयः। ततः परम् आगच्छति कुस्मव्यञ्जनानि। कुस्मव्यञ्जनेषु पश्यामः तदा क, ख, त, ह। कथम् अत्र बहवः जनाः चिन्तयन्ति कथम् अत्र परिवर्तनं भविष्यति, कथम् एतेषाम् उच्चारणं भविष्यति, कथं दन्तव्यसा। बहवः वदन्ति सपेरा वाला सा अस्ति, एवं सपेरा वाला सा अस्ति, अथवा खट्पोड़ वाला सा अस्ति, अथवा शलजम वाला सा अस्ति। एतस्य वक्तव्यस्य आवश्यकता एव न स्यात् यदा वयं सम्यक् उच्चारणं करिष्यामः। कथम् इति उच्चारणस्थानं यदा पठिष्यामः तत्र भविष्यति। ततः परमस्ति व्यञ्जनेषु तत्र अनुस्वारः विसर्गः। नाम संस्कृतसाहित्ये यदा वयं अयोगवाहयेषु पश्यामः जिह्वामूलीयस्य उपध्मानीयस्य च, नाम जिह्वामूलीयोपध्मानीयाभ्यां द्वयोः तत्र आवश्यकता न भवति, तथा उपयोगिता नास्ति।
तथा प्रयोगः न भवति। अतएव केवलं लौकिकसंस्कृतसाहित्ये अनुस्वारः विसर्गः अयोगवाहेषु केवलं द्वौ एव स्तः। तर्हि आहत्य कति अभवन्, कति स्वराः भवन्ति लौकिकसंस्कृतसाहित्ये? अष्टचत्वारिंशत्। न, पूर्वं स्वराणां विषयं वदन्तु। कति स्वराः भवन्ति? त्रयोदश। त्रयोदश स्वराः। अनन्तरं व्यञ्जनानि कानि? पञ्चविंशतिः। कति भवन्ति? व्यञ्जनानि त्रयस्त्रिंशत्। अनन्तरं तत्र इतोपि द्वयं योजयामः। त्रयस्त्रिंशत् त्रयोदश कति अभवन्? अष्टचत्वारिंशत् कथं भविष्यति? षट्चत्वारिंशत्, 13 और 33। तर्हि षट्चत्वारिंशत् 46 46। तस्मिन् इतोपि द्वयं योजयामः, अनुस्वारः विसर्गः च। तर्हि अष्टाचत्वारिंशत् वर्णाः अभवत्। न तदेव अत्र अस्ति। त्रयोदश स्वराः, व्यञ्जनानि वर्गीयाणि व्यञ्जनानि 25 अथवा स्पर्श व्यञ्जनानि 25। ईषत् स्पृष्टमन्तस् ईषत् स्पृष्ट किञ्चित् यत् प्रयत्नं भवति तत् किञ्चिदेव चारणे सहायता भवति। ध्वनिः आगच्छति, लघु प्रयत्नः करणीयः इति, तदा तत्र अन्तस्थः ईषत् स्पृष्ट इति भवति। ईषद् विवृत्, अनन्तरं विवृत्। विवृतं तु स्वराणां। चलतु, इदानीं वयम् आगच्छामः आहत्य किं महोदय? किम्? आहत्य लास्ट आहत्य योग, टोटल योगः। हाँ, इदानीं वयं तत्र माहेश्वरसूत्राणि पठिष्यामः। कानि माहेश्वरसूत्राणि? एकवारम् अहम् उच्चारयामि, ततः परं भवन्तः उच्चारयिष्यन्ति। ऐ उं ह्रीं लृक् इ ऊं ऐ औच् हयवरट् णन् ञमगणनं झभञ् हढधष् जबगडदष् खफछठथ चटतौ कपै रशसर् हल्। माहेश्वर प्राणी माहेश्वरसूत्रं किमर्थम् उच्यते? यदा पाणिनिः एका कथा अस्ति अस्मिन् विषये। पाणिनिः बाल्यकाले कः आसीत्, नाम तस्य पार्श्वे बुद्धिः न आसीत्, मतिः न आसीत्। तदा सः किं कृतवान्? स्वगुरोः पार्श्वे गतवान्, हस्तं दर्शितवान्। गुरुः तस्य रेखां दृष्टवान्। भो बालक, भवतः हस्ते तु विद्यायाः रेखा एव नास्ति, विद्यारेखा नास्ति। भवतः पार्श्वे शिक्षा एव नास्ति, भवान् तु मूर्खः। तदा पृष्टवान् पाणिनिः, गुरु तत्र कुत्र भवति रेखा? दर्शितवान्, एवमत्र भवति रेखा। तदा सः किं कृतवान्? छुरिकया तत्र रेखां निर्मितवान्। अनन्तरम् आगतवान्, गुरुं दर्शितवान्। गुरु महोदय पश्यतु, अत्र रेखा निर्मिता इत्यनेन श्रुत्वा गुरुः यः आसीत् सः बहु प्रसन्नः अभवत्, आशीर्वादं दत्तवान्। गच्छतु, भवान् बहु विद्वान् भविष्यति। दन्तकथा अस्ति, सत्यमपि भवितुं शक्नोति, असत्यमपि। किन्तु नाम यदा वयं योगदर्शनं पठामः तत्र अस्ति सत्य प्रतिष्ठायां क्रियाफलाश्रयत्वम्। नाम यदा सत्यं वदन्ति तदा कश्चित् गुरुः अस्ति, यः कोऽपि अस्ति,
तत्र यत्किमपि वदिष्यति सत्यमेव भविष्यति। यथा दुर्वासा महान् क्रोधी, किन्तु यद् वदति स्म तदेव भवति स्म। न अन्ये एवमेव अस्माकं ऋषयः मुनयः तत्र सन्ति एतस्य उदाहरणरूपेण। ये यद् वदन्ति स्म भाग्यरेखा नास्ति, भाग्यं नास्ति, पुत्रः नास्ति, किन्तु ते आशीर्वादं दत्तवन्तः तदेव वदति। तर्हि सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम्। अनन्तरं पाणिनिः यज्ञं कृतवान्। अन्ते काले आराधयितुं नाम पूजां कुर्वन् आसीत्। केचन वदन्ति ततः परं कृतवान्, अथवा केचन वदन्ति सृष्टेः समापनावसरे भगवान् अथवा तत्र उत्पत्त्यवसरे भगवान् शङ्करः डमरुनादं करोति। तस्मिन्नेव काले यत् डमरुवादनं कृतवान् तेनैव एतानि चतुर्दश सूत्राणि आगतानि। तत्र एकः श्लोकः अस्ति, वृत्तावसाने नटराजराजो धक्कां नवपञ्चवारम्। नृत्तावसाने, नृत्यस्य अवसानसमये, नाम यदा नृत्यं समापितवान्, नर्तनसमये तु आवश्यकं नास्ति डमरुवादनं समीचीनं तस्मिन्नपि भवति, गायनं वादनं कर्तुं शक्नुमः, किन्तु यदा नृत्यस्य समापनं भवति तदा इतोपि सम्यक् प्रकारेण। नृत्तावसाने नटराजराजो, नटानां राजा यः अस्ति तस्यापि राजा, नटराजः नाम नायकः यः अस्ति, नायकानामपि नायकः, महानायकः, कालानामपि कालः महाकालः, देवानामपि देवः महादेवः। भगवान् शङ्करः नृत्तावसाने नटराजराजो ननाद ढक्कां नवपञ्चवारं, ननाद बजाय वादितवान्। किं? ढक्कां, डमरूं। कति वारं वादितवान्? नवपञ्चवारं। नवपञ्च कति अभवन्? 14। चतुर्दश। तर्हि 14 वारं डमरुवादनं 14। किमर्थं कृतवान्? नृत्तावसाने नटराजराजो ननाद ढक्कां नवपञ्चवारम्, उद्धर्तुकामासनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। उद्धर्तुकामान्, उद्धर्तुः नाम उद्धारं कर्तुं तस्य इच्छा आसीत्। केषां? सनकादिसिद्धान्, सनक, सनन्दन, सनातन, सनत्कुमार, एते चत्वारः इतोपि सिद्धपुरुषाणां धारं कर्तुं 14 वारं डमरुवादनं कृतवान्। ढक्कां नादितवान्, ढक्कां निनाद। एतद् विमर्शे शिवसूत्रजालम्। एतस्मिन् विषये यः विमर्शः कृतः सः विमर्शः शिवसूत्रजालम् इत्यनेन प्रसिद्धः। अथवा महेश्वरात् आगतानि अतः महेश्वरसूत्राणि। न अनेन प्रत्याहारस्य निर्माणं भवति, अतः प्रत्याहारसूत्राणि। प्रत्याहारसूत्रम् इतोपि महेश्वरसूत्रं, शिवसूत्रजालम् इत्यादीनि नामानि। तर्हि एकवारम् पुनः महेश्वरसूत्रस्य उच्चारणं करोमि, ततः परं भवन्तः एकः कश्चित् उच्चारयिष्यति। ऐ उं रे लृक् इ ऊं ऐ औच् अयवरट् णन् ञमगणनं धवैं ढढधश् जबगडदश् खफ चठथ चटतौ कपै शशसर् हल्। 14 सूत्राणि अभवन्। इदानीं कः सर्वप्रथमम् उच्चारयितुम् इच्छति, वक्तुम् इच्छति, हस्तम् उत्थापयेत्। एकः शीघ्रं कुर्वन्तु। आनन्दकुमारी कैप्टन महोदय, अस्माकं गणाध्यक्ष। जी महोदय। ऐ ऊण् रील् रिक् ए ओङ् ऐ औच् हयवरट् लण् यमगणनं झभै गडदश् जबगडदश् खफछठत चटतौ कपै सशसर् हल्।
सम्यक्। दीपक पांडे महोदय। ऐ उण रील दृक् ए ओं ऐ औच हय वरट लण यम गणनम झभै घड़ दश जब गड़ दश खप छठत चटतौ कपय शशसर हल। अस्तु। हर्षदा महोदय। आं महोदय। ऐउन् लुलुक् ए औं ऐ औंच हयवरट लण यमगणनम झभै घढधश जबगडदश खफ छठत चटतौ कपै शशसर हल। अस्तु महोदय। सम्यक्। किन्तु यदा यदि भवन्तः शनैः शनैः पठन्ति तदा शनैः शनैः पठन्तु। मध्ये वन्दे भारत भवन्ति, अनन्तरं यत्र कुत्रापि पैसेंजर यः कोऽपि यत्र स्थातुम् इच्छति तत्रैव स्थगनं न मिलित्वा शनैः शनैः पठितुम् इच्छन्ति चेत् एकमेकमेव वर्णं पठन्तु, समस्या नास्ति। किन्तु यदि गतिः वर्धिता भविष्यति तर्हि गतिः समाना स्यात्। ऐ उण रील् ऋक् इ ऊं ऐ औच् तत्र अग्रे जब गण दस् खफ छठत चटतौ। यत्र सूत्रस्य समाप्तिः तत्र एकवारं श्वासं स्वीकुर्वन्तु। मध्ये किन्तु यदा आरम्भं कुर्वन्ति तदा भिन्नता न स्यात्। शिक्षानायक अन्तिम रूपेण उच्चारणं करिष्यति, अनन्तरम् अग्रे चलिष्यामः। भवत्याः तु स्मरणे एव स्यात्। ऐ उन् रील् ऋक् ए ओं ऐ लिल्लिग् औच्। न, अत्र दोषं किञ्चित् वदामि। बहवः पठन्ति कथम् ऐ उण लिल्लिग् पठन्ति। लिल्लिग् ए ओं ए ओच्, अत्र ए ओं अनन्तरम् ऐ औ अस्ति, अतः उच्चारणे भेदः न भविष्यति, तदा समस्या भविष्यति। नाम यत्र कुत्रापि एकस्याः अपि मात्रायाः भवन्तः लाघवम् अथवा दीर्घत्वं कुर्वन्ति तदा व्याकरणशास्त्रे अत्र बेस् अस्ति मूल। यदि अत्रैव समस्या भविष्यति तर्हि भवन्तः सम्पूर्णे व्याकरणशास्त्रे असम्यक् एव ज्ञास्यन्ति। तदर्थमेव वदामि एतस्य स्मरणं कुर्वन्तु। यदि भवन्तः व्याकरणं पठितुम् इच्छन्ति, संस्कृतव्याकरणं पठितुं ज्ञातुम् इच्छन्ति, सन्धिं पठन्तु, समासं पठन्तु, कारकं पठन्तु, यत्किमपि पठन्तु, अथवा प्रत्ययविषये पठन्तु, सर्वत्रापि एतस्य आवश्यकता भवति। अत एव सूत्रेषु मिलति अथवा अन्यत्रापि मिलति। तर्हि भवन्तः एतस्य उच्चारणं सम्यक् प्रकारेण भवतां स्यात्। अत्र वैज्ञानिकतां पश्यन्तु। आ इ उण रील् ऋक्, अत्र आ इ उ रील् ऋ मध्ये किमस्ति? कृपया अनावश्यकं ध्वनिं न उत्पादयन्तु मध्ये, अन्यथा भवतां कृते समस्या भवितुं शक्नोति। तर्हि आ इ उ रील् ऋ एते पञ्च ह्रस्वस्वराः। पश्यन्तु सैन्स् अथवा कथं ते निर्माणं कृतवन्तः। आ इ उ रील् ऋ पञ्च ह्रस्वस्वराः, अनन्तरम् इ उ ऐ औ संयुक्त दीर्घस्वराः चत्वारः, अनन्तरं हा इति त्यजामः यतोहि हकारस्य उच्चारणार्थं एकस्य प्रत्ययस्य निर्माणार्थम् अत्र पुनः हा भारद्वयम् आगतमस्ति। य वा अस्ति ततः परं भाषाविज्ञानं यदा पठामः वयं तत्र लिखितमस्ति य वा इत्युक्ते अर्धस्वरः। तर्हि पश्यन्तु, पूर्वं स्वरः ह्रस्वस्वरः, संयुक्तस्वरः, अनन्तरं ह्रस्वस्वरः, ततः परं व्यञ्जनानि। ते क्रमं पश्यन्तु भवन्तः, कीदृशं वैज्ञानिकमस्ति। तर्हि य व र तः हातः आरभ्य ला पर्यन्तं, नाम एकतः चतुर्पर्यन्तम् अच्। अच् इत्युक्ते स्वराः, अनन्तरं हातः हल् पर्यन्तं, हैवरट्तः हल् पर्यन्तं, नाम
पंचमं यत् सूत्रमस्ति ततः आरभ्य चतुर्दशं पर्यन्तं नाम 10 सूत्राणि व्यञ्जनानां सन्ति। परीक्षायाम् एवमेव प्रश्नाः आगच्छन्ति। माहेश्वरसूत्रेषु स्वराणां कति सूत्राणि सन्ति? अच् इति उच्यते न, तर्हि अच् इत्युक्ते किं? स्वराः। अच् इत्युक्ते किं भवति? स्वराः। स्वराः। हल्, हल् इत्युक्ते व्यञ्जनानि। तर्हि हल् इत्युक्ते किं? व्यञ्जनानि। कति कति स्वराणां कति सूत्राणि भवन्ति? स्वराणां चत्वारि चत्वारि सूत्राणि भवन्ति। व्यञ्जनानां कति सूत्राणि भवन्ति? व्यञ्जनानां 10 सूत्राणि भवन्ति। एवमेव भवन्तः MA नाम परास्नातकस्य प्रवेश परीक्षां ददतु अथवा स्नातकस्य प्रवेश परीक्षां ददतु अथवा ततोपि उपरि TGT, PGT, GIC, LT, असिस्टेंट प्रोफेसर यत्किमपि यदि संस्कृते भवन्तः पठन्ति, संस्कृतविषयम् अधिकृत्य पठन्ति, तर्हि भवताम् अग्रे एवमेव प्रश्नाः आगमिष्यन्ति। तत्र बहु क्लिष्टता न भवति, सरलाः एव प्रश्नाः भवन्ति। केवलं तत्र किञ्चित् ध्यानं दातव्यम्। चलन्तु तर्हि अद्य इदानीम् एतावदेव हातः हल् पर्यन्तं नाम व्यञ्जनानि भवन्ति। अस्मिन् अपि पश्यन्तु, अन्तस्थाः, यतोहि किञ्चित् ध्वनेः आवश्यकता भवति। तत्र तदा यवरल यण यण प्रत्याहारान्तर्गताः। अनन्तरं ञ म अङ्ग अण न एते पञ्चमवर्णाः वर्गाणां। ततः परं झ भ घ ढ ध एते चतुर्थवर्णाः। ज ब ग ड द तृतीयवर्णाः। थ फ छ ठ थ द्वितीयवर्णाः। च ट त प प एते प्रथमवर्णाः वर्गाणां वर्गीयेषु। अनन्तरम् ऊष्म, येषाम् उच्चारणे ऊष्मा निस्सरति, गर्मी न हीट्। यदा भवन्तः वदिष्यन्ति शीतकाले तु सर्वस्मात् निस्सरति न, यदा किमपि वदामः चेत् तत्र आगच्छति स्म। किन्तु मुख्यरूपेण श ष स ह चत्वारः वर्णाः सन्ति, यस्मात् मा निस्सरति। इदानीं कथम् एतेषाम् उच्चारणं सम्यक् कुर्मः? तदर्थं वर्णोच्चारणस्थानम् आगच्छति। वर्णोच्चारणस्थानस्य ज्ञानम् आवश्यकम्। तर्हि सर्वप्रथमम् अस्ति अकुः विसर्जनीयानां कण्ठः। उच्चारयन्तु, एकवारम् अहम् उच्चारयामि, अनन्तरं भवन्तः उच्चारयिष्यन्तु। अकुः विसर्जनीयानां कण्ठः। ध्वनि मन्ये तथा तावत् स्पष्टा नास्ति, तर्हि शिक्षानायक भवती पठतु एकवारम्। अकुह क्षम्यताम्, अकुह विसर्जनीयानां कण्ठः। एवं पश्यन्तु, एषा समीचीनतया जानाति, तथापि एवं नास्ति यत् सर्वे बहुतज्ञाः अभवन्। अहमपि एवं नास्ति यत् अहमपि त्रुटिं न करोमि। यदा ज्ञानं भवति तदा तस्य परिष्कारं कृत्वा वदामि। ज्ञानं न भवति चेत् बं बं तदा हर हर महादेव अस्ति। तर्हि अकुः विसर्जनीयानां कण्ठः। आ इत्युक्ते अकारः। अकारस्य 18 भेदाः भवन्ति। यदा वयं लघुसिद्धान्तकौमुद्यां पठिष्यामः अथवा पाणिनीयव्याकरणं पठिष्यामः अष्टाध्यायीं, तत्र अकारस्य 18 भेदाः भवन्ति। ह्रस्व दीर्घ प्लुत्, अनन्तरम् उदात्त अनुदात्त स्वरित्, त्रिगुणकं त्रीणि, कति अभवन्? 3 into 3 9। तस्यापि भेदद्वयम्, अनुनासिक अननुनासिक। तर्हि 9 गुणकं 2 कति अभवन्? 18। तर्हि आ इ उ रि एतेषां वर्णानाम् 18 भेदाः भवन्ति। आ इत्यनेन अकारः 18 भेदाः। उ इत्युक्ते कवर्गः। कवर्गः नाम क ख ग घ ङ। अत्र सर्वत्रापि हलन्त भविष्यति। अत्र लिखितं नास्ति, यतोहि इमेज् अस्ति, अहं कर्तुं न शक्नोमि।
तर्हि सर्वत्रापि किन्तु भवन्तः जानन्तु सर्वत्र यदि परीक्षायाम् आगच्छति इत्यस्मिन् के वर्णाः भवन्ति अथवा कः वर्णः अस्ति इत्यनेन गुणितः वर्णः भवति। तर्हि एकस्मिन् क एवमेव लिखितं भविष्यति, अपरस्मिन् स्थाने का हलन्त इति युक्तं। तर्हि मूलरूपेण व्यञ्जनम् अस्ति हलन्तयुक्तं, तत्र अकारः इति केवलम् उच्चारणार्थं भवति। तर्हि उ क ख ग घ ङ बहवः किं पठन्ति का आ का इति नास्ति न, समुद्घाटयन्तु किञ्चिदेव। अनन्तरं ततः परम् अस्ति हकारः, तथापि परं विसर्जनीयः नाम विसर्गः। तर्हि अकारस्य क ख ग घ विसर्गः एतेषां वर्णानाम् उच्चारणं कण्ठेन भवति। कण्ठः कुत्र अस्ति? अत्र अस्ति, यत्र रेड रेड दृश्यते न, गले में खरास, विक्स की गोली लो, खिच खिच दूर करो, दृष्टवन्तः न? प्रचारं दृष्टवन्तः वा न? तथैव अत्र अस्ति। तथैव आगच्छति। तु कण्ठः अस्मात् एव ध्वनिः आगच्छति, वदन्तु अ अ आ अ ओ ओ ग ग घ घ ग ह ह विसर्गः। विसर्गः हकारवत् ध्वनिः आगच्छति न, रामः श्यामः कण्ठः न। चलं, तर्हि अग्रे अस्ति, एकवारं पुनः उच्चारयामः। तर्हि भवन्तः वदन्तु अको विसर्जनीयानां कण्ठः। अकुह विसर्जनीयानां अग्रे इचु यशानां तालु। इचु यशान् एकवारं पुनः वदामः, इचु यशानां तालु। इचु यशानां तालु। हाँ, तर्हि इचु यशानां तालु मध्ये पश्यामश्चेत् इ इत्युक्ते इकारः, इकारस्यापि 18 भेदाः, चु इत्युक्ते चवर्गः, च छ ज झ ञ, यकारः परं षकारः। एवं अत्र एतेषां वर्णानाम् उच्चारणं तालुना भवति। तर्हि चु च छ ज झ ञ, य यकारः, च षकारः। तर्हि यथा च च ज झ ञ इति उक्तवन्तः, तथैव जिह्वां यदा यू शेप मध्ये कुर्मः न, जिह्वा अस्ति, जीभ, यहाँ समझिए मेरी जीभ है न, भवन्तः अधः मम चित्रं दृश्यते, तत्र द्रष्टुं शक्नुवन्ति। तर्हि जिह्वाम् इति मम पश्यन्तु, तर्हि चिन्तयन्तु मम जिह्वा अस्ति, हस्तः नास्ति। अत्र जिह्वा अस्ति, यू शेप कुर्वन्ति यदा, तदा किं भवति? षकारस्य ध्वनिः सम्यक् आगमिष्यति। यथा च च ज च ञ य, यस्मात् तालुना आगच्छति ध्वनि, अत्रापि च च च न, दन्तानां सहायता न स्वीकरणीया, स्वयमेव ध्वनिः आगच्छति। दन्तानां सहायतां स्वीकुर्वन्ति चेत् समस्या भविष्यति एव। ज्ञातवन्तः? आम्। अस्तु, अत्र पश्यन्तु, एकनिमेषम् अहं स्वीकरोमि एतदर्थं। अत्र चित्रमपि स्वीकरणीयं, न जाने
किं करणीयमासीत् द्रष्टुमासीत् चलति अत्र भवताम् उपस्थितिः ऑटोमेटिक भवति कश्चिदपि एवं न वक्तुं शक्नोति यत् महोदय अहम् आसम् भवान् मम वीडियो न स्वीकृतवान् न तर्हि अत्र भवत् तालु ततः परम् अग्रे चलामः अग्रे अस्ति ऋटुरषाणां मूर्धा वदन्तु तर्हि ऋटुरषाणां मूर्धा इत्यनेन किं भवति ऋ इत्युक्ते ऋकारस्य 18 भेदाः अनन्तरं टु इत्युक्ते टवर्गः ट ठ ड ढ ण ततः परं र अनन्तरं षकारः तर्हि मूर्धन्य मध्ये मध्ये षकारस्य उच्चारणं कथं कुर्मः इति अहं वदामि यथा घण्टी भवति न घण्टी घण्टी मध्ये किं भवति अधः एकः नाम तत्र यत् पेण्डुलं मध्यमेन भवति न यदा तत्र घर्षणं करोति तदैव तस्य तु ध्वनिः आगच्छति न बीच का जो है उसको निकाल लेंगे तो ध्वनि आएगी घंटी में आगमिष्यति न हाँ तदैव तथैव अत्रापि अस्ति यदा जिह्वा तस्मिन् स्थाने स्पर्शं करोति यत्र स्थानं कथं वदन्तु न री ट ठ ड ढ न यत्र स्पर्शं करोति जीवा तत् स्थानमेव अस्ति मूर्धा तर्हि का अस्ति एवं कां परिकुर्वन् पूर्वं किम् आसीत् सामान्यतया यू सेप् आसीत् इदानीं तथा न करणीयम् इदानीं कीदृशं भवन्तः करिष्यन्ति जिह्वा अस्ति न जिह्वाम् उपरि कुर्वन्तु यदा तत्र उपरि गमिष्यति स्वयमेव षकारस्य ध्वनिः आगमिष्यति यथा ट ठ ड ढ ण तत्र स्पर्शं करोति जिह्वा उपरि गच्छति तथैव ष ष ष न स्वयमेव उच्चारणं भविष्यति तत्र एवं वक्तव्यस्य आवश्यकता एव नास्ति वक्तुम् आवश्यकता एव नास्ति यत् मूर्धन्य ष इति लिखन्तु वदन्ति स वदन्ति मूर्धन्य स लिखन्तु तर्हि तत् समीचीनं नास्ति भवन्तः स्वयमेव उच्चारणं करिष्यन्ति शुद्धम् उच्चारणं भविष्यति तदा इति मूर्धन्य ष इत्यस्य आवश्यकता न भविष्यति तर्हि रि ऋकारस्य 18 भेदाः टवर्गः ट ठ ड ढ ण रकारः अथवा रेफः ततः परं षकारः ष तर्हि ऋटुरषाणां मूर्धा एक बार उच्चारयन्तु भवन्तः ऋटुरषाणां मूर्धा अत्र भवन्तः द्रष्टुं शक्नुवन्ति चित्रे अथवा स्वयमेव अनुभवं कुर्वन्तु स्वयमेव वदन्तु यदा यत्र जिह्वा स्पर्शं करोति तत्रैव मूर्धा अस्ति तत्र चित्रस्य अथवा अन्यस्य कस्यापि आवश्यकता नास्ति अस्माकं पद्धतिः अस्ति वैज्ञानिकी पद्धतिः अतः समस्या एव न स्यात् अनन्तरम् अस्ति ऋतुलसानां दन्ताः एक बार उच्चारयामः ऋतुलसानां दन्ताः अत्र बहुवचने किमर्थं दत्तम् इतः पूर्वं वयं पठितवन्तः अको विसर्जनीयानां कण्ठः इचु यशानां तालु तर्हि तालु किमस्ति नपुंसकलिङ्गे अतः तालुः न भवति तालु अनन्तरं ऋटुरषाणां मूर्धा अत्रापि विसर्गः नास्ति अत्र किमर्थं विसर्गं दत्तवन्तः बहुवचने दत्तवन्तः कश्चित् नवीनः अस्ति वक्तुं शक्नोति हस्तम् उत्थापयेत् कोऽपि वक्तुम् इच्छति किम्
बहुत सारे नाम बहवः भवन्ति। दन्त बहूनि सन्ति न तर्हि अरुणा महोदया वदति अकारान्त पुल्लिङ्ग शब्दः बहवः दन्ताः भवन्ति, एकः दन्तः भवति, भवति अथवा बहवः किम्? यदि कस्यचित् एक दन्तः भवति अथवा दन्तौ भवतः तदा एतेषां वर्णानाम् उच्चारणं कर्तुं न शक्नोति, अतः अत्र दन्तानां सहायता आवश्यकी भवति। भवन्तः स्वगृहेषु द्रष्टुं शक्नुवन्ति, यस्य गृहे वृद्धाः सन्ति तेषां मुखे दन्ताः न सन्ति, तदा ते एतेषां वर्णानाम् उच्चारणं कर्तुं न शक्ष्यन्ति, ते कर्तुम् असमर्थाः। ते के वर्णाः? त्रिकारस्य 12 भेदाः भवन्ति, यतोहि अस्य दीर्घत्वं न भवति, न दीर्घाभावात् 12 भेदाः, किन्तु पाणिनीय शिक्षानुसारं त्रिकारस्य एकः एव भेदः। यदा वयम् अग्रे पठिष्यामः श्वः परश्वः वा तदा तत्र द्रक्ष्यामः वयं। तर्हि त्रिकारस्य पाणिनीय शिक्षानुसारं पृच्छति चेत् एकः एव भेदः, केवलं ह्रस्वः एव, किन्तु अध्यायानुसारं पश्यामः चेत् तत्र लकारस्य 12 भेदाः भवन्ति, यतोहि तत्र दीर्घाभावात् ह्रस्वः अनन्तरं प्लुत च उदात्त अनुदात्त स्वरित् अनुनासिक अननुनासिक इत्यनेन भेदेन। तु इत्युक्ते तवर्गः त थ द ध न, बहवः पठन्ति ता था दा धा न, एवं नास्ति, अत्र आकारान्तः नास्ति, न तु अकारान्तः एव अस्ति। अतः एव उच्चारणं समीचीनं। त्रि त थ द ध न अनन्तरं द त, दन्तानां जीवा यदा स्पर्शं करोति तस्य पार्श्वे गच्छति तदा स्वयमेव गन्तव्य सकारस्य उच्चारणं भवति। एवं न वक्तव्यं महोदय, सपेरा वाला सा लिखिए, सपेरा वाला सा, सलजम वाला सा, खट्कोण वाला सा वदन्ति सर्वत्र, दन्तानां सहायतां स्वीकुर्वन्ति किन्तु वदन्ति तर्हि किन्तु यदि अस्माकं ज्ञानम् अस्ति कथम् एतेषां वर्णानाम् उच्चारणं कुर्मः तदा स्वयमेव वयं सम्यक्। अत्र समस्या तु नास्ति। अत्र भवन्तः सुन्दराः दन्ताः आगताः, तर्हि तुलसानां दन्ताः, एकवारं लसानां दन्ताः अस्तु, अग्रे चलामः। यथा वयं पूर्वं पठितवन्तः तस्यैव उपपद्मानीयानाम् उक्तौ, अत्र किमस्ति? सन्धियुक्तं सूत्रेषु यदा पश्यामः चेत् सन्धियुक्तं पदं नास्ति, तत्र लिखितमस्ति उपोपद्मानीयानामूष्ठौ, तत्र मूष्ठौ इति लिखितमस्ति, अहं पृथक् अत्र लिखितवान् अस्मि। तर्हि उकारस्य अपि किं भवति? 18 भेदाः। उकारस्य 18 भेदाः, ततः परं पु इत्युक्ते पवर्गः, प प प प म, अनन्तरम् उपद्मानीयः, अत्र लिखितमस्ति पु उपद्मानी, द्वयोः सन्धिः अभवत्, तर्हि पु इति अभवत्। उपूपद्मानीयानां, नाम्नाम् यत्र भवति षष्ठी न, कथनस्य अस्याः उकारस्य पवर्गस्य तथा च उपद्मानीयस्य एतेषां वर्णानाम् उच्चारणं उष्ठाभ्यां भवति, नाम उष्ठानां सहायतया भवति। तर्हि उकारस्य 18 भेदाः भवन्, पफ बभम, अत्र समस्या एव नास्ति। उपद्मानीयः कः? पूर्वमेव बोधितवान्, पकारात् अथवा फकारात् पूर्वं यदि विसर्गः अस्ति तर्हि पफाभ्यां प्रागर्ध विसर्गसदृशः उपद्मानीयः। तर्हि पकारात् फकारात् पूर्वं विसर्गस्य उच्चारणम् अर्धविसर्गवत् करणीयम्, अथवा सामान्यरीत्या वदामि चेत् यः वर्णः पकारः अस्ति चेत् तस्य अर्धपकारं योजयन्तु, पाव्यञ्जनं योजयन्तु, पकारः अस्ति चेत् पाव्यञ्जनं योजयन्तु, अनेनैव भवतां स्पष्टता भविष्यति। अत्र समस्या एव नास्ति। अत्र एवं न वक्तव्यम् अर्धविसर्गः
कथं तस्य उच्चारणं करणीयम् अत्र भवतां समस्या एव न भविष्यति, कदापि न भविष्यति। केवलं जीवामूलीयेषु किं भवति, कखाभ्यां प्रागर्धविसर्गसदृशं, तर्हि का अथवा खा, ततः पूर्वं यदि विसर्गः अस्ति अर्धविसर्गवत् भवति, पा अथवा फा ततः पूर्वं यदि विसर्गः अस्ति विसर्गवत् भवति। तर्हि भवतां तस्मिन् केवलं तस्य वर्णस्य अर्धम् उच्चारणं कुर्वन्तु, स्वयमेव तत्र सर्वं भविष्यति। तु उपोपद्मानीयानाम् ऊष्ठौ इत्यनेन अभवत्। अग्रे चलामः। अत्र पश्यामः ऊष्ठौ। ऊष्ठौ अत्र किमर्थं दत्तम्? यतोहि ओष्ठद्वयं भवति। यदा वयं पठितवन्तः अधरं मधुरं वदनं मधुरं मधुराधिपतेरखिलं मधुरं, पठितवन्तः वा न? अधरं मधुरं वदनं मधुरं मधुराधिपतेरखिलम्। तर्हि अधरं मधुरम्, अधरं धरः यः अस्ति अधः अस्ति न, तो अधरं मधुरं, यस्य अधरम् अधरोष्ठः मधुरः अस्ति। तर्हि उपरितनोष्ठस्य नाम तु न जानामि, मन्ये तस्य नाम ओष्ठः एव, अधः आसीत् अतः अस्य नाम अधरोष्ठः इति लिखितवन्तः। तर्हि ओष्ठद्वयं भवति, अथवा उपरितनोष्ठः अधरोष्ठः। तर्हि ओष्ठद्वयं, तस्मात् अत्र ओष्ठौ इति लिखितम्। एकेन ओष्ठेन किमपि न भवति, एकस्य ओष्ठस्य सहायतया किमपि कर्तुं न शक्नुमः, तदर्थमेव अत्र लिखितमस्ति उपद्मानीयानाम् ओष्ठौ, ओष्ठाभ्याम् एव अत्र उच्चारणं कर्तुं शक्नुमः। समीचीनम्। अस्य उदाहरणं कथं? दशकुमारचरिते एकस्य पात्रस्य ओष्ठभङ्गः अभवत्। तदा तस्मिन् दण्डी महोदयः एवं लिखितवान् यत् तत्र ओष्ठवर्णानां कदापि सः ओष्ठशब्दस्य उच्चारणं न कृतवान्। नाम ओष्ठवर्णाः तस्मिन् आगताः एव न। पश्यन्तु कवेः कल्पनाशीलताम्। अस्माकं संस्कृते तु यथा पृथिव्याः बहूनां नामानि सन्ति, केवलं तस्मिन् भेदः अपि भवति, आवश्यकं नास्ति भिन्न भिन्न नामानि सन्ति एकस्य, किञ्चिदेव भेदः भवति। केवलम् अस्माकम् एव ज्ञानं न भवति यत् अस्य अर्थः कः अस्ति, किमर्थम् एतत् तत्र उल्लिखितं। यतोहि धातूनां विषये यदा अहं पाठयिष्यामि किञ्चित् द्वित्राणि उदाहरणानि अहं सूचयिष्यामि। अग्रे अस्ति, अग्रे पश्यामः। अग्रे अस्ति एदैतोः कण्ठतालु। तत्र एत् ऐत् द्वयोः वर्णयोः कण्ठतालुना उच्चारणं भवति। अत्र अस्ति समाहारद्वन्द्वसमासः। कण्ठतालु इत्यस्य समाहारः अभवत्, अतः कण्ठतालु इति अभवत्। कथम् एतस्य उच्चारणं वयं करिष्यामः? तर्हि एकारः, एत् ऐत् एकारः, एकारः इत्युक्ते आ इ। अत्र किमस्ति? कण्ठ। कण्ठस्य उच्चारणस्थानं किम्? अकुः विसर्जनीयानां कण्ठः। कण्ठस्य वर्णः कः? स्वरः। अ आ क कवर्ग। स्वरः नास्ति महोदय, स्वरः, तदर्थमेव पृच्छामि न। तर्हि स्वरः कः अस्ति? अकारः। तर्हि केवलम् अनेन यदि भवतां स्मरणे कण्ठतालु इति अस्ति अथवा एदैतोः किमपि अस्ति, तस्य वर्णोच्चारणस्थानं वयं ज्ञातुं शक्नुमः। अथवा कण्ठतालु इति स्मरणे अस्ति किन्तु कस्य वर्णस्य भवति स्मरणे नास्ति, तर्हि कण्ठस्य अकुः विसर्जनीयानां कण्ठ इत्यनेन सूत्रेण तालोः किं भवति? व्यशानां तालु। तर्हि इकारस्य किम् अभवत्? तालु। तर्हि आ इ इति मिलित्वा कण्ठतालु अभवत्। कथं? तर्हि आ इति मिलित्वा किं भविष्यति? आ इति आयोगः इ,
पठितवन्तः भवन्तः गुणसन्धिं यदि तर्हि आ अथवा आ के बाद ई रील री आए तो क्रमशः ए ओ अर अल हो जाते हैं। पठितवन्तः वा न पठितवन्तः चेत् अग्रे पठिष्यन्ति ये तत्र सन्धिं पठिष्यन्ति। गुणसन्धि मध्ये अस्ति तर्हि आ इ इति मिलित्वा ए भवति। भवतां प्रश्नः भवितुं शक्नोति महोदय ऐ किमर्थं न भविष्यति। अच्छा एका वार्ता इतोपि अत्र ह्रस्व आकारः स्यात् अथवा दीर्घ आकारः स्यात् तत्रापि तथैव ह्रस्व इकारः स्यात् अथवा दीर्घ इकारः स्यात् तत्र समस्या नास्ति। तत्र केवलं नियमः कः अकारः ततः परम् इकारः तर्हि ए भवति। किन्तु आ इ ततः परं दीर्घसन्धिः यदा भवति यत्र वृद्धिः अस्ति ऐ अकारात् परं यदा ए आगच्छति तदा भवति ऐ वृद्धिः अभवत्। वृद्धि अस्मात् कारणात् अत्र ऐ इत्यपि भविष्यति। अत्र लिखितम् अस्ति एत् ऐत् तर्हि एत् इत्युक्ते एकारः ऐत् इत्युक्ते ऐकारः द्वयोः वर्णयोः उच्चारणं कण्ठतालुना भवति अथवा एतस्य उच्चारणस्थानं कण्ठतालु अस्ति। अग्रिमम् अस्ति ओदौ ओदोतौः ओदौतोः कण्ठौष्ठं नाम ओत् औत् ओत् इत्युक्ते कण्ठौष्ठं कथं भविष्यति कस्मादपि ध्वनिः आगच्छति कृपया म्यूट् कुर्वन्तु। ध्वनिः आगच्छति तर्हि ओत् इत्युक्ते ओकारः ओकारस्य निर्माणं कथं भवति आ अनन्तरम् उ आ उ इति मेलयित्वा ओकारः भवति। तथैव अकारात् परं यदा ओ भवति औ इति भवति। तर्हि अकारस्य उच्चारणस्थानं कण्ठः उकारस्य उच्चारणस्थानं ओष्ठः ओष्ठौ तर्हि कण्ठौष्ठम् इति अभवत्। कण्ठः च ओष्ठौ च कण्ठौष्ठं समाहारद्वन्द्वसमासः। भवन्तः पश्यन्तु समाहारद्वन्द्वसमासस्य उच्चारणं यत् पठन्ति तस्मिन् पश्यन्तु कीदृशं व्याकरणम् अपि अस्ति सर्वमपि अस्ति। सन्धिं पठन्ति तत्रापि समासः अस्ति कारकम् अस्ति किं सूत्रम् एकेन सह सम्बन्धः अन्यस्य अथवा अपरस्य भवति तदपि वयं क्रमशः पठन् चलामः। तर्हि ओदौतोः कण्ठौष्ठम् ओत् औत् ओ औ द्वयोः वर्णयोः उच्चारणस्थानं कण्ठौष्ठम् इत्यनेन भवति। अनन्तरम् अस्ति वकारस्य दन्तौष्ठं व यदा वदामः व व व ओष्ठयोः सहायता भवति तथा च दन्तानामपि सहायता भवति। यदि भवतां पार्श्वे दन्ताः न सन्ति चिन्तयन्तु दांत है ये नहीं है दांत नहीं है क्या है वेदांती है अवदन वेदांती यदि वेदांती है येषां पार्श्वे दन्ताः न सन्ति ते वेदान्तिनः। तो दांत ही नहीं है तो कैसे तदा वकारस्य अपि उच्चारणं कर्तुं न शक्नुमः। कश्चित् वृद्धः अस्ति तस्य पार्श्वे गच्छन्तु भवन्तः अनन्तरं तत्र वदन्तु बाबा बोलिए व ते वकारस्य उच्चारणं सम्यक् कर्तुं न शक्नुवन्ति न ते वदिष्यन्ति द यत्र येषां पार्श्वे ओष्ठाः न सन्ति ओष्ठौ न भवन्ति सम्यक् अथवा दन्ताः न सन्ति तर्हि तुलसा नाम दंता उनको बुलवा के देखिए एक एक वर्ण दादा बोलिए द कहेंगे ब अथवा ध अन्यत् किमपि वदिष्यन्ति किन्तु तद् न वदिष्यन्ति अथवा समीचीनतया ध्वनिः न आगमिष्यति। कदाचित् भवन्तः अवगन्तुं शक्नुवन्ति किन्तु ध्वनिः समीचीना तदर्थमेव वदन्ति ये तुतला रहे हैं ये कापि समस्या भवति यां समस्या भवति वा गच्छति स्पर्शं करोति अथवा दन्ताः न सन्ति वा ओष्ठौ सम्यक् न भवता तदा एवं समस्या भवितुं शक्नोति। नासिकानुस्वारस्य अनुस्वारवर्णानां उच्चारणस्थानं नासिका भवति नाम नासिकया अनुस्वारस्य उच्चारणं भवति। अनन्तरं वदन्ति न केवलम् अनुस्वारवर्णस्य न यमङ्गडनानां नासिका च अत्र एकः न इतोपि अस्ति यम अङ्ग अण न
तो यहाँ पर ना के बाद जो है आकार का चिन्ह नहीं रहेगा ना। नियम अंगण अंग अण ना, बाद में ना में आ नाम रहेगा। नियम गणना नाम नासिका च नाम न्यम अंग अण न एतेषां वर्णानां सरलरूपेण स्पर्शव्यञ्जनानि वयं पठितवन्तः अथवा वर्गीयाणव्यञ्जनानि पठितवन्तः। तत्र वर्गीयव्यञ्जनेषु ये पञ्चमवर्णाः बताम तो अंगा ञ ण न म कर्मसु एतेषां वर्णानाम् उच्चारणं नासिकया अपि भवति। कथं जानीमः? नाक के ऊपर ऐसे उंगली रखिए दोनों ना, अंगुली स्थापयन्तु अनन्तरं वदन्तु ञ अ अ अ अ। तदा किं भविष्यति? अत्र घर्षणं भविष्यति। किन्तु यदा वदन्तु क क क त प, किमपि घर्षणं नास्ति। गूंजने लगा, वाइब्रेशन हुआ, समझ लीजिए नाक से बोल। पुरातनं गीतं वयं यदा शृणुमः तत्र नासिकया एव वदन्ति श्रुतवन्तः वा न? पुराना गीत हाँ सुने हैं? महोदय, हाँ। डार डार ये वाला। अस्तु, चलन्तु। बहूनि गीतानि सन्ति, आनन्दः आगच्छति, सर्वमपि श्रोतव्यम्। आधुनिकेषु गीतेषु अहं तु केवलं म्यूजिक् इति श्रोतुम् आङ्ग्लम् इंग्लिश सॉन्ग शृणु। यतोहि मह्यं सङ्गीतं रोचते। सङ्गीतं सम्यक् भवति, किं वदन्ति ते न जानामि। द्वितीयं यदा किमपि पठितुम् इच्छामि, अन्यत्र मनः न गच्छेत्, तदर्थमपि सङ्गीतं शृणु। येन अन्यस्य कस्यापि अन्यत्र ध्वनिः अपि न गच्छति, मनः अपि न गच्छति, तोपि मम कार्यमपि भवति। चलन्तु, समीचीनं। तर्हि अद्य शान्तिमन्त्रम् उक्त्वा विरमामः। श्वः कश्चित् कः करिष्यति? श्वः आरभ्य एकमेकं सुभाषितमपि वयं वदिष्यामः। कश्चिदेकः सुभाषितं वदेत् अथवा अद्यापि भवन्तः वक्तुम् इच्छन्ति चेत् वक्तुं शक्नुवन्ति। कश्चित् अस्ति वीरः धीरः कवीरः, यथा अस्ति शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे। अत्र किमस्ति? प्रायः अनुष्टुप् छन्दसि एव तत्र भवन्ति नाम अस्माकं सुभाषितानि। तर्हि शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो नहि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं, पर्वतेषु पर्वतेषु माणिक्यं न प्राप्यते, मौक्तिकं न गजे गजे। ये गजाः भवन्ति वृद्ध गज नाम येषां बलपौरुषः अधिकः भवति, तादृशाः गजाः, तेषां मौक्तिकं भवति मस्तके। तर्हि सर्वेषु गजेषु मौक्तिकमपि न भवति। तथैव उदाहरणं वदति साधवो नहि सर्वत्र चन्दनं न वने वने। साधवः साधुजनाः सर्वत्र न भवन्ति, न तु चन्दनं नाम चन्दनस्य वृक्षाः सर्वत्र न भवन्ति। साक्षी महोदय वदति श्वः अहं वदिष्यामि। शोभनम्, उत्तमम्। तर्हि अनुष्टुप् छन्दसः एवं भवति लयः प्रायः सर्वाणि प्रायः अधिकाधिकानि सुभाषितानि अनुष्टुप् छन्दसि एव सन्ति। केवलं यथा नीतिशतकेषु अस्ति सर्वेषां छन्दसां तत्र प्रयोगः, अन्य छन्दांसि अपि सन्ति। तर्हि अद्य शान्तिमन्त्रं कः करिष्यति? शान्तिमन्त्रं करिष्यति अद्य पाण्डे महोदय। अस्तु, दीपक महोदय करोतु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया,
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सम्यक् बहुशोभनं सर्वेभ्यः अपि धन्यवादः। भवतां कस्यचित् कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। द्वितीयं यथा वदन्ति न, कश्चित् सुभाषितं भवति, श्लोकः भवति, तेन पठन्तु, तस्य उच्चारणं समीचीनतया कुर्वन्तु, प्रसन्नतया कुर्वन्तु। अनेन किं भविष्यति? अनेन आनन्दः आगमिष्यति। गद्यमपि पठन्ति, श्लोकरूपेण पठन्ति न। रामः गृहं गच्छति, पार्वती महोदया हस्तम् उत्थापयति, दीपक महोदयः शान्तिपाठं कृतवान्। पंडिताः किं कुर्वन्ति? एवमेव तु वदन्ति न। पार्वती महोदया वदतु, किं प्रष्टुमिच्छति? आं महोदय, मम प्रश्नः अस्ति स्वराणाम् अष्टभेदः कथम् अभवत्? स्वराणाम् अष्टादश भेदाः कथम् अभवन्? अभवन्। तर्हि ह्रस्व दीर्घ प्लुत तीन भेद हो गए अकारस्य न। ह्रस्व अकारः, दीर्घ अकारः, प्लुत अकार। अनन्तरं तस्य भेदः इतोपि भवति उदात्त अनुदात्त स्वरित। तर्हि ह्रस्व उदात्तः, दीर्घ उदात्तः, प्लुत उदात्तः। ह्रस्व अनुदात्तः, दीर्घ अनुदात्तः, प्लुत अनुदात्तः। ह्रस्व स्वरितः, दीर्घ स्वरितः, ह्रस्व स्वरितः, दीर्घ स्वरितः, प्लुत स्वरितः। तीन न हो गए ना। अनन्तरं तस्मिन् अपि भेदद्वयं भवति, अनुनासिक अननुनासिक। तर्हि ह्रस्व उदात्त अनुनासिक, ह्रस्व उदात्त अननुनासिक, ह्रस्व अनुदात्त अनुनासिक, ह्रस्व अननुदात्त अनुनासिक। एवमेव अष्टादश भेदाः भवन्ति। व्याकरणं यदा सम्यक् पठिष्यति ज्ञास्यति। अन्यस्य कस्यचित्? धन्यवादः महोदय। राहुल तिवारी महोदयस्य। गुरुजी, अभी आपने बताया ए दो तो या ओ दो तो, गुरुजी इसमें एत और ऐत या ऊत और औत ये सब क्या है? क्योंकि हम लोगों ने ए और ए पढ़ा है, ओ और ओ पढ़ा है। तत्र व्याकरणानुसारं तपरस्तत्कालः इति सूत्रमस्ति। अनेन सूत्रेण तद्वदति यत् तस्यैव बोधाः स्यात्। यथा अकारः अत्र लिखितं न, तर्हि अकारेण अष्टादश भेदाः आगताः। तत्र तथा तस्य अवगमनं न स्यात्। अन्यस्य वर्णस्य अथवा तेषां तोपि न भवन्तः अवगच्छन्तु। तदर्थम् एव एत् ऐत् ऊत् इत्यादिकम् आगतम्। एत् इत्यनेन एकारस्येव, ऊत् इत्यनेन उकारस्येव बोधाः स्यात्। अस्तु, अन्येषां तु प्रश्नः नास्ति मन्ये।